श्रीमन्नारायणीयं पञ्चमस्कन्धपरिच्छेदम् इरवयवदशकं ऋषभुनिचरितमु प्रियव्रतस्य प्रियपुत्रभूतादाग्नीद्रराजा दुदितो हि नाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्यैकृतयज्ञकर्मा अभिष्टुतस्तस्र मुनीश्वरैस्त्वं राज्ञ स्वतुल्यं सुतमत्यमानः स्वयं जनिष्येऽहमिति ब्रुवाण स्थिरो ददा बर्हिषि विश्वमूर्ते नाभिप्रियाया मथमेरुदेव्यां त्वमंशतो भूः वृषभाभिधानः आलोकसामान्यगुणप्रभाव प्रभाविताशेषजनप्रमोदः त्वयि त्रिलोके भृतिराज्यभारं निधायनाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गत किलानन्दपदं पदन्ते इन्द्रस्वदुत्कर्षकृतादमर्षाद् ववर्षनास्मिन्न जनाभवर्षे यदा तदा त्वं निजयोगशैत्या स्ववर्षमेन जितेन्द्रदत्तां कमनीं जयन्ती मतोद्वहान्नात्मा रताशयोऽपि अजिजनत्तत्र शतं तनूजान् येषां क्षितीशो भरतोग्रजन्मा न वा योगिवरानवान्ये पालयन् भारतवर्षकण्डान् तैकात्वशीतिस्तव शेषपुत्रास्तपो बलात् भूसुरभूयमियुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यान्वितमुक्तिमार्गं स्वयं गतः धा पिसाच चेर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचारकृत्स्नां महीमहीनात्मरसाभिलीनः शयुव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्य परं स्वरूपं दवाहृताङ्गः कुटकाचले त्वं तापान्ममापा कुर्वाथ नाथ अनु इरुवदि अव दशकं समाप्तम् नारायण नारायण गोविन्द श्रीमन्नारायण नारायण गोविन्द नारायण नारायण गोविन्द लक्ष्मी नारायण नारायण गोविन्द